costume. They were fun. स्वामिनिष्ठः नकुलः इति कथां श्रावयामि। एकस्मिन् ग्रामे एका महिला आसीत्। तस्याः एकः लघुः शिशुः आसीत्। सा एकं नकुलमपि पालितवती आसीत्। सः नकुलः प्रतिदिनं शिशुना सह क्रीडति स्म। तेन सह कन्दुकेन क्रीडति स्म, क्रीडनकैः क्रीडति स्म। एवमेव शिशुं पश्यन् भवति स्म सः नकुलः। एकवारं किं जातं, सा महिला जलमानेतुं घटं स्वीकृत्य तडागं प्रति गतवती। तदा नकुलस्य समीपे गमनवेलायां वदति, मम शिशुः शयनं कृतवान् अस्ति अन्तः, भवान् सम्यक् तस्य रक्षणं करोतु, तं शिशुं पश्यन् भवतु, सः चेष्टां न कुर्यात् अथवा तस्य व्रणादिकं न स्यात्, तथा रक्षणं करोतु भवान्। अहं तावता तडागात् जलम् आनेष्यामि इति उक्त्वा शिशोः माता तडागं प्रति गतवती घटं स्वीकृत्य। तदा सा तडागे जलं पूरयन्ती आसीत्। अत्र किं जातं, गृहे शिशुः शयनं कुर्वन् आसीत्। तदा शिशोः समीपे एकः सर्पः आगतः। मन्दं मन्दं सर्पः अन्तः गृहस्य अन्तः आगत्य शिशोः शय्यायाः समीपेऽपि आगतः। पुष्! तदा नकुलः तं सर्पं पश्यति। इदानीम् एषः सर्पः शिशुं दशति इति भीत्या सः नकुलः सर्पस्य उपरि आक्रमणं कृतवान्। नकुलसर्पयोः युद्धमेव जातं तत्र। नकुलः सर्पं ताडितवान्, दष्टवान्। एवं कृत्वा कृत्वा सः सर्पः मरणं प्राप्तवान्। सः सर्पं दष्टवान् इति कारणात् नकुलस्य मुखं रक्तसिक्तं जातं। तदा सर्पं मारयित्वा शिशोः रक्षणं कृतवान् नकुलः। अनन्तरम् एतत् सर्वं कथनं मातुः समीपे, महिलायाः समीपे श्रावयामि इति उक्त्वा सः नकुलः द्वारस्य समीपे आगत्य स्थितवान्। सा महिला तडागात् जलम् आनीतवती तावता। अनन्तरं गृहम् आगत्य द्वारस्य समीपे स्थितवती। तदा तत्र नकुलः आसीत्। नकुलस्य मुखे रक्तमासीत्। तद्दृष्ट्वा सा महिला भीतिं प्राप्तवती। अरे, एतत् किं जातं? नकुलस्य मुखे रक्तमस्ति। अहम् अस्य उपरि, नकुलस्य उपरि विश्वासं स्थापयित्वा अत्रैव मम शिशुमपि त्यक्त्वा गतवती। प्रायः एषः मम शिशुं खादितवान् इति सा भीतिं प्राप्तवती। शिशुः मरणं प्राप्तवान् अस्ति इति भीत्या कोपेन सा किं कृतवती, यं घटं सा आनीतवती, जलं पूरयित्वा तं घटं तस्य नकुलस्य शिरसि पातितवती। दुडुम् इति घटः नकुलस्य शिरसि पतितः। तदा नकुलः तु मरणं प्राप्तवान्। तदा माता अन्तः गत्वा तत्र पश्यति, शिशुः तु क्रीडन्नेव अस्ति। शिशोः शय्यायाः समीपे एकः सर्पः मृतः अस्ति। सर्पं पश्यति। तदा तस्याः महती खिन्नता जाता। अरे, अहं तु किं कृतवती? अहं तु अविचिन्त्य नकुलं मारितवती। इदानीं किं करोमि? सः तु स्वामिनिष्ठः आसीत्,
मम शिशोः रक्षणं कृतवान् आसीत् सः नकुलः, परन्तु अहम् अविचिन्त्य कार्यं कृतवती, तं नकुलं मारितवत्येव इति बहु दुःखेन रोदनं कृतवती। अतः कदापि जीवने अविचिन्त्य किमपि कार्यं न कर्तव्यम्। सर्वदा विचिन्त्य कार्यं कर्तव्यं भवति। अविचिन्त्य किमपि कार्यं न करणीयम्। दिने अपरां कथां श्रावयतु। पुनः मिलामः। धन्यवादः। More stories by